प्रतिभा भगिनी श्रूयते वा? आं श्रूयते महोदय। यस्य ज्ञानदया सिन्धो रगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रियै चामृताय च। अथ शब्दवर्गः। शब्दे निनाद निनद। शब्दे निनाद निनद। शब्दे निनाद निनद। ध्वनिध्वानरवस्वनाः। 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 स्वाननिर्घोषनिर्ह्राद। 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 नादनिस्वाननिस्वनाः। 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 आरवारावसंराव। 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 विरावा अथ मर्मरः। विरावा अथ मर्मरः। विरावा अथ मर्मरः। स्वनिते वस्त्रपर्णानाम्। स्वनिते वस्त्रपर्णानाम्। स्वनिते वस्त्रपर्णानाम्। भूषणानां तु शिञ्जितम्। भूषणानां तु शिञ्जितम्। भूषणानां तु शिञ्जितम्। निक्वाणो निक्वणः क्वाणः। निक्वाणो निक्वणः क्वाणः। निक्वाणो निक्वणः क्वाणः। क्वणः क्वणनमित्यपि। क्वणः क्वणनमित्यपि। क्वणः क्वणनमित्यपि। वीणायाः क्वणिते प्रादेः। वीणायाः क्वणिते प्रादेः। वीणायाः क्वणिते प्रादेः। प्रक्वाण प्रक्वणादयः। प्रक्वाण प्रक्वणादयः। प्रक्वाण प्रक्वणादयः। कोलाहलः कलकलः। कोलाहलः कलकलः। कोलाहलः कलकलः। तिरश्चाम्वाशितमृतम्। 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 स्त्रीप्रतिश्रुतप्रतिध्वाने। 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 गीतं गानमिमे समे। गीतं गानमिमे समे। गीतं गानमिमे समे। धन्यवादः। So people who want to chant, please raise your hands. I would encourage other people in the group also to raise hands so that they can read. People who can read up to seeing the exam can raise your hand. Only for youngsters, I am insisting on memorization. For others, you can. Sri Lalita. Sri Lalita, start.
Sri Lalita Sriram, Vijaya Sri Vaidyanathan, I think, right? So what is the name you assigned? Okay, we have that too. Varun Nanduri. Namaskaraha Mahodaya. I want to tell from Swarga Varga Satvarancha Palam Torna. Swarga or what is it? Swarga Varga Mahodaya Satvarancha Palam Torna. Satvarancha Palam Torna. Start. Satvarancha Palam Torna Avilambitamaashu cha Satata Narata Shiranta Santata Viratanisham Nityanavaratajasram Apyathatisayo Bharaha Ativela Bhrashatyarthati Matrotgadhanirбharam Tivraikantaनि Kantani Gadhabadhadrhani cha Klibe Shighradya Satvesya Trishvesham Satvagamyate Kuberastryambakasakhaha Aksharaad Guhyakeshwaraha Manushya Dhanadaha Rajarajo Dhanadhipaha Kinnaresho Vaishravanaha Paulastyo Naravahanaha Yakshaikapingailavilashreeda Punyajaneshwaraha Asyodhyanam Chaitraratham Putrastunalakubaraha Kailasasthanamalakaa Purvimanantu Pushpakam Asyat kinnarah kim purushah turangavadano mayuh nidhirnashe vadirbhedah padmashankhadayo nidhehe mahapadmascha shankho makarkachhapo mukundakunda neelascha kharvascha nidhayo nava iti swargavargah atha vyomvargah Dyo dve striyama brahmyoma pushkaramambaram nabhontariksham gaganam anantam suravartmakham vyadvishnu padam vatu humsyakasha vihayaso pinago pidyurapi syat tadavyayam tarapathah shabdaguno meghadvaram mahavilam vihayasya kune pumsi gagane punnapumsakam iti vyomvargah atha digvargah दिशस्तुककुभः काष्ठा आशाश्च हरितश्चिताः प्राच्यवाचि उदिच्यस्ताः पूर्वदक्षिणपश्चिमाः उत्तरादिगुदीची स्याद्दिश्यन्ति प्राच्यवाची प्रतीच्यस्ताः प्राच्यवाची प्रतीच्यस्ताः पूर्वदक्षिणपश्चिमाः उत्तरादिगुदीची स्याद्दिश्यन्तु त्रिषु दिग्भवे अवाग्भवम् अवाचीनम् उदीचीनमुदग्भवम् प्रत्यग्भवम् प्रतीचीनम् प्राचीनम् प्राग्भवम् त्रिषु इन्द्रो वह्निः पितृपतिर्नैऋतो वरुणो मरुत् कुबेर ईशः पतयः पूर्वादीनां दिशां क्रमात् रविः शुक्रो महीसूनुस्वर्भानुर्भानुतो विधुः बुधो बृहस्पतिश्चेति दिशां चैव तथा ग्रहाः ऐरावतः पुण्डरीकः वामनः कुमुदोऽञ्जनः पुष्पदन्तः सार्वभौमः सुप्रतीकश्च दिग्गजाः कर्ण्यो भ्रमुकपिला पिङ्गलानुपमाः क्रमात् ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती क्लीबाव्ययन्त्वपदिशं दिशोर्मध्ये विदिक्स्त्रियाम् अभ्यन्तरं त्वन्तरालं चक्रवालं तु मण्डलम् अभ्रमेघो from Abramego next time. धन्यवादः Udita स्वर्गवर्गः वदामि 30 पर्यन्तम् स्वरव्ययं स्वर्गनाक त्रिदिवत्रिदशालयाः सुरलोकोद्यो दिवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम् अमरा निर्जरा देवास्त्रिदशा विबुधासुराः सुपर्वाणः सुमनसस्त्रिदिवेशादिवौकसः आदितेयादिविशदो लेखा अदितिनन्दनाः आदित्यारुभवो स्वप्ना अमर्त्या अमृतान्धसः बर्हिर्मुखाग्रतुभुजो गीर्वाणादानवारयः वृन्दारका दैवतानि पुंसि वा देवतास्त्रियाम् आदित्यविश्ववसवस्तुषिता भास्वरानिलाः महाराजिकसाध्याश्च रुद्राश्च गणदेवताः विद्याधराप्सरो यक्षरक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकसिद्धो भूतो मी देवयोनयः असुरादैत्यदैत्येयदनुजेन्द्रादिदानवाः
शुक्रशिष्यादिति सुताः पूर्वदेवासुरद्विषः सर्वज्ञा सुगतबुद्धो धर्मराजस्तथागतः समन्तभद्रो भगवान् मारजिल्लोकजिज्जिनः षडभिज्ञो दशबलो द्वयवादी विनायकः मुनीन्द्रश्रीधनः शास्ता मुनिः शाक्यमुनिस्तुयः सशाक्यसिंह सर्वार्थसिद्धशौद्धोधनिश्च सः गौतमश्चार्कबन्धुश्च मायादेवी सुतश्च सः। एतावत्। धन्यवादः, उत्तमरीत्या उक्तवती, धन्यवादः, उत्तमप्रयत्नः। अमित महोदय, अमित अमित 241093@gmail.com. Amit. Can you unmute yourself, Amit Mahodaya? Do you want to say something? Hello. Namo Namah Mahoday. Do you want to say Aham something? Swargavargah vadami. Avashyam. Swargavargah. Uchitam. Swaravyam Swarganakatri Divatridasalayah Surloko Devdivode Striyam Klive Trivishtabam Amra Nirjara Devas Tridasa Vibhudah Surah Suparvanas Sumanas Tridivesha Divaukashah आदितेया दिविशदो लेखा अदितिनंदना आदित्यादिभो स्वप्ना अमर्त्या अमृतांधसः बर्हिर्मुखाः क्रतुभुजो गीर्वाणा दानवारयः वृन्दारका दैवतानि पुंषि वा देवता स्त्रियाम् आदित्य विश्ववस्वस्तुषिता भास्वरानिलाः महाराजिक साध्याश्च रुद्राश्च गणदेवताः विद्याधरा सरो यक्ष रक्षो गंधर्व किन्नराः। धन्यवाद महोदय। धन्यवादः। विशालाक्षी। विशालाक्षी। Swargavarga Balabhadra from Balabhadra it is. Balabhadra Pralambhagno Baladevoच्युताग्रजः रेवती रमणो राम कामपालो हलायुधः नीलाम्बरो रौहिनेयः तालाङ्को मुसलीहली सङ्कर्षणशीरपाणिः कालिन्दी भेदनो बलः मदनो मन्मथो मारः प्रद्युम्नो मीनकेतनः कन्दर्पो दर्पको नङ्गः कामपञ्चशरस्मरः शम्भारिर्मनसिजः शम्बरारिर्मनसिजः कुसुमेषुरनन्यजः पुष्पधन्वा रतिपतिर्मकरध्वज आत्मभूः अरविन्दमशोकं च चूतं च नवमल्लिका नीलोत्पलं च पञ्चैते पञ्चबाणस्य सायकाः उन्मादनस्तापनश्च शोषणस्तम्भनस्तथा सम्मोहनश्च कामस्य पञ्चबाणाः प्रकीर्तिताः ब्रह्मसूर्विश्वकेतुः स्यात् अनिरुद्ध उषापतिः लक्ष्मी पद्मालया पद्मा कमला श्रीहरिप्रिया इन्दिरा लोकमातामा श्रीरोदतनया रमा भार्गवी लोकजननी क्षीरसागरकन्यका शङ्खो लक्ष्मीपतेः पाञ्चजन्यश्चक्रं सुदर्शनं कौमोदकी गता खङ्गो नन्दकः खड्गो नन्दक कौस्तुभो मणिः
चापशार्ङ्गमुरारेस्तु श्रीवत्सो लाञ्छनं स्मृतम् अश्वाश्च शैभ्यः सुग्रीव मेघपुष्प बलाहकाः सारथिर्दारुको मन्त्री शुद्धवश्चानुजो गदः गरुत्मान् गरुड धन्यवाद गरुत्मान् गरुडालेन हाँ राम राम धन्यवाद सम्यक् उक्तवती दक्षा unable to hear you. Daksha unable to hear you. Looks like she's not. Okay. Vaibhavi. दिग्वर्ग Okay. दिशास्तु कपुवक्ताश्च आशाश्च हरितश्चताः प्राच्यवाची प्रतीचस्याः पूर्वदक्षिणपश्चिमाः उत्तरादिगुदीची स्यात् दिशां त्रिषु दिग्भवेत् अवाग्भवमवाची दिश्यन्तु त्रिषु दिग्भवेत् दृश्यन्तु त्रिषु दिग्भवेत् अवाक्भवमवाचीनमुदीचीनमुदग्भवं प्रत्यग्भवं प्रतीचीनं प्राचीनं प्राग्भवं त्रिषु इन्द्रो वह्निः पितृपतन्नैऋतो वरुणो मरुत कुबेर ईशः पतयः पूर्वाधीनां दिशां क्रमात् रविः शुक्रो महीसोऽनुस्वर्पानुर्पानुजो विदुः विदुःशुक्तान् बुद्धो बृहस्पतिर्चेति दिशां चैव तथा ग्रहाः ऐरावत्य पुण्डरीको वामनः कुमुदोऽञ्जनः पुष्पदन्तस्सार्वभौमस्तु प्रतीकश्च दिग्गजाः करण्योऽभ्रमुप कपिला पिङ्गैलानुपमाक्रमात् ताम्रकर्णी शुभ्रदन्ती चाङ्गा चाङ्गावतीश्वरी ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती चाङ्गना चाञ्जनावती श्रीभाव्ययं त्वपदिशं धीशोर्मध्ये विदिक्रियाम् अभ्यन्तरं त्वन्तरालं चक्रवालं तु मण्डलम् अभ्रमेदो वा From Abram, you can tell next time. Rupa Sudha Bhagini. महोदय दिग्वर्ग दिशस्तु आशाश्च हरितश्च ताः प्राची प्रतीश्चस्ता पूर्वदक्षिण पश्चिमः प्राच्यवाची प्रतीश्चस्ता पूर्वदक्षिण पश्चिमाः उत्तरादिगुदीची स्यात् दिश्यं तु त्रिषु दिग्भवेत् अवाग्भवमवाचीनमुदीचीनमुदग्भवं प्रत्यग्भवं प्रतीचीनं प्राचीनं प्राग्भवं त्रिषु इन्द्रो वह्निर्पितृपतिर्नैऋतो मरुत् कुबेर ईशः पतयः पूर्वादीनां दिशां क्रमात् रविशुक्रो सूनु सर्भानुर्भानुजो विदुः
बुधो बृहस्पतिश्चेति दिशां चैव तथा ग्रहाः ऐरावतः पुण्डरीको वामनः कुमुजो वामजनः पुष्पदन्तः सार्वभौमश्चुप्रदीकश्च दिग्गजाः करिण्यो भ्रमुकपिला पिङ्गलानुमात् शुप्रदन्ति कन्नी शुप्रदन्ति ताम्रकन्नी शुभ्रदन्ति चाञ्जनावती क्लीबाव्ययं तव दिशो मध्ये विधिः स्त्रियाम् अभ्यन्तरं तराळं चक्रवालं तोरणम् असवरकिल धन्यवाद। अरुण कुमार तंगवे। नमो नमः। श्रूयते वाचि? श्रूयते। I'll say Swargavarga. Swar avyayam Swarganaga Tridiva Tridashalayah Suraloko Dhyodivave Sriyam Tribe Trivishtapam Amara Nirjara Deva Tridasha Vibuddha Surah Suparvanas Sumanatah सुपर्वानः सुमनसः त्रिदिवेशादिवौकसः आदिथेया दिविशदः लेखा अतिथिनन्दनाः आदित्या रुभवो स्वप्ना अमथान्दतः बर्गेर्मुखा क्रतुभुजो बर्हिर्मुखा क्रतुभुजो गीर्वाणा दानवारयः वृन्दारका दैवतानि पुंसिवा देवता श्रियां दशल गुरुजी। ओके, धन्यवाद। थैंक यू। मीनाक्षी वैकलत्तु। You hear me? Can you hear me? I can hear you. Namaste. Which part? Can you hear me? I can hear you. Meenakshi Bhagini, I can hear you. Yeah, okay. I will recite Digvarga from Himam Chandramas Chandra. Okay, Imam Chandra. Please. I need the screen. I will. Please tell. Yeah, Himam Chandramas Chandra Hindu Kumuda Bandavaha. Himam Chandramas Chandra Hindu Kumuda Bandavaha Vidusudam Subram Shul Oshadhisho Nishapatihi Abjo Jaiva Trikasomo Glairmurganka Kalanidhi Diggajassadaro Nakshatriya Sakshapakaraha. Clean, please. Kalatu Shodasho Bhago Bimbo Stri Mandalam Trishu. Further screen. Bhiktam Sakala Kandheva Pumsyardhordham Samem Shake Chandrika Kaumudi Jyotsna Prasadastu Prasannata Kalankankau Lanchanam Cha Chinnam Lakshma Cha Lakshanam Sushama Parama Shobha Shobha Kantir Dutischavihi Avasyayastu Niharastuša Tusharastu Hinam Himam Praleyam Mihikachata Himani Himasamhati Shitam Gune Tadvadarthaha
सुषीमशिशिरो जडः तुषारशीतलशीतो हिमः सप्तान्यलिङ्गकाः ध्रुवा औत्तानपाधिः स्यात् अगस्त्य कुम्भसम्भवः मैत्रावरुणिरस्यैव लोपामुद्रा सधर्मिणी नक्षत्रवृक्षम्भं तारा तारकाप्युडुवा स्त्रियाम् फर्दर स्क्रीन स्त्रियाम् दाक्षायिण्योऽश्वनीत्यादितारा अश्वयुगस्विनी राधा विशाखा पुष्येतु सिद्ध्यतिष्यौ स्रविष्टया समाधनिष्ठा शुक्रोष्टपदा भाद्रपदा स्त्रियः मृगशीर्षं तस्मिन्नेवाग्रहायणी you can tell next time. Okay, thank you. धन्यवादः. गोविंदराज केशवन. गोविंदराज केशवन. गोविंदराज केशवन. You are self-muted. You have to unmute yourself to start. Srideva? Sure. I'll start from Swargavarga, Mahodaya. Swaravyayam Swarganaka Tridashalayah Suraloko Dyotivau Tve Striyam Klibe Trivishtabam Amara Nirjara Devas Tridasha Viputa Shurah Suparvanas Sumanasaha Tridiveshadivaukasah Aditeyadi Vishato Leka Aditinandanaha Adityaribavo Swapna Amartya Amartantasah Bahirmukha Shrutubhujo Girvanadanavarayah Vrindaraka Daivatani Pumsi Vadevata Striyam Aditya Vishwavasavas Tushita Baswara Nilaha Maharajika Satyascha Rudrascha Ganatevataha Vidyadharapsaro Yaksha Raksho Gantharva Kinnaraha Pishacho Guhyakaha Sitto Bhuto Mitdevayonayaha Hasura Daitya Deyas Danujendraridanavaha Shukrasishyadi Tishuta Purva Deva Suratvishaha Sarvajnasugato Vritto Dharmarajas Tadagataha Samandabhadro Bhagavan Mara Jillokajijjanaha Shadabhigno Dashabalo Advayavadi Vinayakaha Munindrashi Ganashasta Munishakya Munistuyaha Sashakya Simha Sarvartha Siddhaha Sashakya Simha Sarvartha Siddha Sauteya Saudho Danishchasaha Saudamascha Gautamascharka Bandhuscha Maya Devi Sudascha Saha Brahma Surajeshto we can tell next time. Next time I'll tell you. Thank you. Daksha. नमस्कारः महोदय, श्रूयते वा? श्रूयते.
I'm going to tell from Chodhyamakshepaabhiyoga. Shabdavargah. Chodhyamakshepaabhiyogo शापाक्रोशो दुरेशना अस्त्रीजाटुचतुस्लाघा प्रेम्णा मिथ्यादिकथनम् संदेशवाग्वाजितं स्यात् वाग्भेदास्तुतिषुत्तरे ऋषति वाग्कल्याणी स्यात् कल्यातु शुभात्मिका अत्यर्थमधुरं सान्त्वं सङ्गतं हृदयं गमं निष्ठुरं परुषं ग्राम्यं मश्लीलं सुनृतं प्रिये सत्येथसङ्कुलक्लिष्टे परस्परपराहते लुप्तवर्णपदं गस्त्रं निरस्तं त्वरितोदितम् अम्बूकृतं सनिष्ठीवम् अबद्धं स्यादनर्थकम् अनक्षरमवाच्यं स्याद् आहतं तु मृषर्थकं सोल्लुण्ठनं तु सोत्प्रासं मणितं रतिकूजितं श्राव्यं हृद्यं मनोहारी विस्पष्टं प्रकटोदितम् अथ मृष्टमविस्पष्टं वितथं त्वन्तरं वचः सत्यं तथ्यमृतं सम्यक् अमूनित्रिषु तद्वति शब्दे Sorry. Please unmute yourself. In this Shabda Ninada, you can tell next week. धन्यवादः. Because I'm still teaching that. So still 5 rounds is not over. So, Umesh Padlekar. Namaste. Namaste, Mahodaya. I wanted to say the Surya Aryamata Aditya in Kala. Please tell. the Dig Varga, right? Yeah. Suryaryamāditya dvadashatmadivakaraah bhaskaraah skarabragna prabhakara vibhakaraah भास्वत् विवस्वत् सप्ताश्व हरिदश्वोष्णरश्मयः विकर्तनार्कमार्तण्ड मिहिरारुणपूषणः द्युमनिस्तरणि मित्रश्चित्रभानो विरोचनः विभावसु ग्रहपतिस्तुषां पतिरहर्पतिः भानुर्हंस सहस्रांशु तपनः सविता रविः पद्माक्षस्तेजसाम्राज राशि छायानाथस्तमिस्रः कर्मसाक्षी जगच्चक्षुर्लोकबन्धुस्त्रयीस्तनु कर्मसाक्षी जगच्चक्षुर्लोकबन्धुस्त्रयीतनुः प्रद्योतनो दिनमणि खद्योतो लोकबान्धवः इनो भगो धामनिधिश्चांशुमाल्याब्जिनीपति सुरो तन्मोऽध्यामनिधि पद्मिनी वल्लभो हरिः माठरः पिङ्गलो दण्डश्चण्डांशो पारिपार्श्वकः सुरसूतोरुणो नूरुः काश्यपीर्गरुडाग्रजः परिवेशस्तु परिधिः परिवेशस्तु परिधिरूपसूर्यकमण्डले किरणोऽस्रमयुखांशु गभस्ति घृणिरश्मयः भानुकरो मरीचिस्त्री पुंसयोर्धीर्दितिस्त्रियां स्युप्रभारुग्रुचिस्त्वीड्भा भाश्च विद्युतिदीप्तयः रोचि शोचिरुभे क्लीबे प्रकाशोद्योत आतपः कोष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वति तिग्मं तीक्ष्णं खरं तद्वत् मृगतृष्णा मरीचिका. Very good. Venkateshwaran Gopala. Namaskar. Please unmute yourself. Please. Yes. 352. Start, sir.
ओके। ब्राह्मी तु भारती भाषा धीर्वाग्वाणी सरस्वती व्याहार उत्तिर्लपितं भाषितं वचनं वचः अपभ्रंशोपशब्दश्चास्त्रे शब्दस्तु वाचकः तिङ्सुबन्तचयो वाक्यं क्रिया वा कारकान्विता श्रुतिस्त्री वेद आम्नाय स्त्री धर्मस्तु तद्विधिः स्त्रियामृक् साम यजुषी इति वेदास्त्रयस्त्रयी शिक्षेत्यादिश्रुतेरङ्गम् ओङ्कार प्रणवौ समौ इतिहासपुरावृत्तमुदात्ताद्यास्त्रय स्वराः आन्वीक्षिकी दण्डनीतिस्तर्कविद्यार्थशास्त्रयोः आख्यायिकोपलब्धार्थ पुराणं पञ्चलक्षणं प्रबन्धकल्पना कथा प्रवक्लिका प्रहेलिका स्मृतिस्तु धर्मसंहिता समाहृतिस्तु संग्रहः समस्या तु समासार्थ किंवदन्ति जनश्रुतिः वार्ता प्रवृत्तिवृत्तान्त उदन्तस्यात् तदाह्वयः आख्याह्ये अभिधानञ्च नामधेयञ्च नाम च पूतिराकारणाह्वानं संहूतिर्बहुभिः कृता विवादो व्यवहार स्याद् उपन्यासस्तु वाङ्मुखम् उपोद्धाता उदाहार शपनं शपथः पुमान् प्रक्षोभयोग। धन्यवादः सर। वेणुकोसरी। हरि ओम। स्वर्गवर्ग ऐरावतो भ्रमतांग। ओके। ऐरावतो अभ्रमातंग ऐरावणाभ्रमुवल्लभाः आदनी वज्रमस्त्री स्यात् कुलशिं विदुरं पविः शतकोटिस्वरुशंभो दम्भोलि ऋषि निर्द्वयोः व्योमयानं विमानो स्त्री नारदध्यासुरर्षया स्यात् सुधर्मा देवसभा पीयूष अमृतं सुधा मंदाकिनी वियद्गंगा स्वर्णदी सुरदीर्घिका मेरु सुमेरुर् हेमाद्रि रत्नसानुः सुरालयः पंचैते देवतरवो मंदार पारिजातकः संतान कल्पवृक्षच्च पुंसी वा हरिचंदनम सनत्कुमारो वैधात्र स्वर्वैद्या वश्विनी सुतौ स्वर्वैद्या वश्विनौ सुतौ अश्विनी सुतौ नासत्या वश्विनौ दस्रा वाश्विनेया च तावुभौ स्त्रियां बहुष्प अप्सरस सर्वेश्या उर्वशी मुखा घृताची मेनका रंभा उर्वशी च तिलोत्तमा सुकेशी मंजुघोषाध्या कथ्यन्ते अप्सरसो बुधैः आहा। धन्यवाद। रामकृष्ण। Ramakrishnan sir. From where you want to tell? Yes sir. Suyadeva Mahoday. Suyate, from where do you want to tell? Namaste sir. Swargavarga Satvaram Sapalam Purnam. Satvaram Sapalam. Okay, start. Satvaram Sapalam Purnam Avilambitama Suchan Sutatana Ratha Santa Santata Virata Nishan Nityana Varata Jasram Apyata Dishayo Baraham Adivera Brisat Yattam Yattam Adimatro Gada Nirbaram Tivrai Kantani Kantani Gada Bhada Dridhani Cha Klebe Sigratya Satvesya Trishvesham Satvagami Kubera Strayambaka Sako Yakshara
दुह्यकेश्वरः मनुष्यधर्म धनदो राजराजो धनाधिपः किन्नरेशो वैश्रवणः पौलस्त्यो नरवाहनः पिङ्गलबिल सीदपुण्यजनेश्वरः अस्योद्यानं चैत्ररथं पुत्रस्तु नलकूबरः कैलासस्थानमलका विमानं तु पुष्पकं स्यात् किन्नर किं पुरुषः तुरङ्गवदनो मयुः निर्दिनो निधिर्नाशेवधिर्भेता पद्मशङ्कादयो निदेः महापद्मश्च पद्मश्च शङ्गो मकरकच्छपौ नीला च चर्चा च हृदयो नवाम् अत व्योमवर्गः व्योमवर्ग नेक्स्ट क्लास। धन्यवाद। We'll continue in next class. स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु। धन्यवादाः सर्वेभ्यः राम राम राम।